येनोदात्त तपः चयेन सततं सन्न्यस्तमाभूषिता ब्रह्मानन्दरसेन सिक्तमनुसा शिष्याश्च सम्भाविता ब्रह्माण्डं नवरागरञ्जितवपुहस्तामलगवधृता सोऽयं भूतिविभूषितः गुरुवरः निखिलेश्वरः पातु माम्। मोहध्वान्तमदान्धताग्रहवता चक्षुंषि चोन्मीलयन् यश्चक्रे रुचिराणि तानि दयया ज्ञानाञ्जनाभ्यञ्जनैः व्याप्तं यन्महसा जगत्त्रयमिदं तत्त्वप्रबोधोदये तं वन्दे निखिलेश्वरं निजगुरुं सर्वार्थसिद्धिप्रदाम्। मातङ्गी भुवनेश्वरी च बगुला धूमावती भैरवी ताराच्छिन्न शिरोधरा भगवती श्यामा रमा सुन्दरी दातुं न प्रभवन्ति वाञ्छितफलं यस्य प्रसादं विना तं वन्दे निखिलेश्वरं निजगुरुं सर्वार्थसिद्धिप्रदाम्। लोकेशो हरिरम्बिका स्मरहरो माता पिताभ्यागता आचार्यः कुलदेवता यतिवरो वृद्धस्तथा भिक्षुकः नैते यस्य तुलां व्रजन्ति कलया यस्य प्रसादं विना तं वन्दे निखिलेश्वरं निजगुरुं सर्वार्थसिद्धिप्रदाम्। आज मैं ऐसे महान मानव की गाथा यह स्तोत्र कहने जा रहा हूँ जो जीवन के प्रत्येक आयाम को स्पर्श करके राम की तरह मर्यादित, कृष्ण की तरह सतत चैतन्य, सप्तर्षियों की तरह सतत भावगम्य और अनंत तपः पुंज से सम्मिलित व्यक्तित्व हैं। ऐसे सद्गुरुदेव डॉक्टर नारायण दत्त श्री माली जी, जिन्हें हम सन्यासी स्वरूप में योगीराज स्वामी निखिलेश्वरानंद जी कहते हैं, इस स्तवन के एक एक श्लोक उनके इसी सन्यासी स्वरूप का वर्णन है। आज सिद्धाश्रम का प्रत्येक योगी इस बात को अनुभव करता है कि निखिलेश्वरानंद जी ही सिद्धाश्रम के प्राण स्वरूप हैं। ऐसा लगता है कि एक साथ ब्रह्मा, विष्णु और महेश के पास हम बैठे हों, एक साथ हिमालय के आगोश में विराजमान हों, एक साथ संपूर्ण ब्रह्मांड को अपने आप में समेटे हुए हों, उन्हीं व्यक्तित्व का नाम स्वामी निखिलेश्वरानंद जी है। वास्तव में योगीश्वर निखिलेश्वरानंद संपूर्ण ब्रह्मांड की अद्वितीय विभूति हैं। परमहंस स्वामी निखिलेश्वरानंद जी का व्यक्तित्व अपने आप में अप्रतिम, अद्भुत और अनिर्वचनीय है। उनमें हिमालय सी ऊंचाई, सागर की तरह गहराई और आकाश की तरह निर्मलता है।
जीवन के प्रति उनका उन्मुक्त सरल और सहृदय भी, वेद कर्मकांड और शास्त्रों के प्रति उनका अगाध विस्तृत ज्ञान, मंत्रों और तंत्रों के विषय में पूर्णतः जानकारी, यह एक पहला ऐसा व्यक्तित्व है जिसमें प्रत्येक प्रकार की साधनाएं समाहित हैं। उच्च कोटि की वैदिक और दैविक साधनाओं में जहां वे अग्रणी हैं, वहीं अवघड़ स्मशान और साबर साधनाओं में भी अपने आप में अन्यतम हैं। निखिलेश्वरानंद स्तवन पूज्यपाद गुरुदेव के विविध स्वरूपों की झलकियां मात्र हैं। यह कालजयी रचना है जिसका प्रत्येक श्लोक अपने आप में अर्थवत्ता लिए हुए हैं, जिसका प्रत्येक अक्षर अपने आप में पुण्यदायक है, जिनका प्रत्येक श्लोक अपने आप में मंत्र है और गंगा की तरह पवित्र और सिद्धाश्रम की तरह उदात्त है। यह स्तवन इस प्रकार का है कि जितनी बार भी हम सस्वर पाठ करें, उतनी ही दिव्यता और पवित्रता हमारे शरीर में प्रवेश करती है। ऐसा लगता है कि संपूर्ण रूप से निखिलेश्वरानंद जी ही हमारे पूरे शरीर में उतर आए हैं। चेहरे की कांति बदल जाती है, एक आभा मंडल पूरे शरीर में व्याप्त हो जाता है। शरीर में बल, ओज, साहस और क्षमता पूर्ण हो जाता है। इस स्तोत्र का पाठ गृहस्थ व्यक्ति के लिए तो अत्यंत आवश्यक है, जिसके माध्यम से उनके जीवन के पाप, ताप, शोक, संताप, दुख, दारिद्र्य, कष्ट, पीड़ा मिट जाते हैं और वह अपने आप में पूर्णता अनुभव करने लगता है। एक रोमांच से आप्लावित हो जाता है। उसे ऐसे लगता है जैसे वह मानसरोवर में गोता लगा रहा है। ऐसा लगता है कि जैसे वह संपूर्ण ब्रह्मांड में विचरण कर रहा हो। वास्तव में मृत्यु लोक के वासियों का यह सौभाग्य है कि इस स्तवन के माध्यम से पूज्यपाद निखिलेश्वरानंद जी के चरणों में प्रणिपात करते हुए, अपने आंसुओं से उनके चरणों को धोते हुए, उनके विराट स्वरूप का पहचान करते हुए अपने प्राण तत्व को जागृत कर सकते हैं। यह कुंडलिनी शक्ति को प्रभावित करने वाली, जागृत करने वाला स्तोत्र है। इस पाठ के माध्यम से प्रत्येक गृहस्थ व्यक्ति, चाहे वो किसी वर्ण में पैदा हो, जाति में पैदा हो या किसी क्षेत्र में रहता हो, इस स्तोत्र के माध्यम से अपने मनोकामनाओं को पूर्ण कर सकता है। आध्यात्मिक और भौतिक क्षेत्र में वह इस पाठ के माध्यम से अद्वितीय बन सकता है। चिराक्षै गुरुवदे श्रियै दीर्घकाय विदुरमविदारे नवनिधि अत स्वप्रिचार्य अथ प्रहररूपै सद्गुणै गुरौर्देवांशेयां निखिलहृदयेश्च मापरौ गुरुर्देवां देवां निखिलवयोगी सरपरौ परिपूर्णं देयां विचरति अणिमादिशतरौ
श्रूयते कलो सन्न्यासं वै न च श्रियपरैर्नाम परे दिव्यात्मां त्वं परिवद च ब्रह्माण्डनमना सौचिन्त्यं देवभवति नमनः वै निखिलयो सौदेवमात्म्य अवतरित भूमिग्रहीति दिवसे दशं वै गतीति भवेत् स्पन्दितमहो महं देवं व्यग्र इहमिदसदौ पूर्णगति वै निखिल त्वां प्राणात्तं भवति वस्वाशमहो महसिद्धिस्पर्शं नव भवति नित्यं करति मौद्योगिस्पर्शं चरणकणपूर्णं समहो ऋषिर्साक्ष्या पूर्ण भवति महतं चन्दन इति गुरो रूपं देव त्ववच गुणगानं श्रिय इति नमो सिद्धयोग सकलगुणगाना त्ववैति त्वविकल्पवृक्षो गुणग्रहीता नेत्र हिरण्यो त्वदैगानं पूर्ण गुरुवर भवेत् पूर्ण श्रियता मौसिदाश्रां वै न च भवत रोगश्रथ इति दिवो सूर्यश्रेण लिखतु गुणपूर्णत्वैति च शशिर्भूमौ त्वं त्ववगुणैवौ प्राप्त इति च निखिल भूमौ व्यक्तं भवच औत्सुक्य सुरवदे भवोद्रूप भव्यरचयिति विधाता करो तेजस्वीषु भवति करुणः नेत्र इति वै मयेन्वक्षरूपं जलदिवसतारं बलमहो कामः भीष्म श्रुतयुत इति पूर्णदमहो नवोढसौन्दर्य प्रभु च प्रतुरेकमदधि महादेव यक्षसुरगणप्रहेच्चक्षु
श्रुति यदिर्लेख्यां साक्ष्य भवतमहाश्रु प्रवमहो वमूर्च्छत्वं वै न कमलभवस्लक्ष्मा प्रचुरते गुरौर्वै शान्तत्वं जलदिव पुषाराश्रयतु च भवेत् क्रोधो द्रुपं प्रहर प्रवदावाग्निनयतः सर्वोद्ज्ञानं करुणप्रभस्नेह प्रचरुता नौ सामर्थ्यं वै श्रियतनिखिलेष्मा प्रणतु च हरिस्तेषां तत्त्वा भवत जनकल्याण इति वै समस्त ब्रह्माण्ड ज्ञानदवद श्रेयां परित च ऋषिर्वै हुङ्कार क्वच क्वदच शास्त्रार्थ कर्तुम् अहंकारेण श्लथ भवतु योगी न श्रियता महो सिद्धायोग न च भवत सौख्यं परपरम् वदीर्व्याघ्र रूपं स्वति निवसतः पूर्णमदने क्रोधाग्निर्वै प्रखरहिमशैले वदतु नवोढासौन्दर्य श्रीदजलदिहास्य वैदना भवेत् सर्वसिद्ध न च वदति पूर्वस्वैति च मौत् शान्तं क्षेमा भवत श्मशाना प्रवदवा कठोरूपं सर्वभ्रिकुटिकुटिलालित्यगति वै नवोढासौन्दर्य स्मरति सुरनवनन्दन इति प्रबुद्धं नित्यं भवति निर्वाण इति च क्षिपूर्णत्वं श्रेयं द्युति भवत ब्रह्माण्डमयति लश्रेयत्वं श्रियं मम मधुरपूर्णसदुते निखिल त्वं रूपत्वं भवति दिव्यां च वदत हिमौ पूर्णकृत्यं वसनभवजन्मौ च निशिरा भवेशिख्यं मेरुं शिखिर इति वेगेन वसिष्ठ
भवति च गिरिर्गवरं च भवति भववेदर्घ्यश्रुति च दिवो दिव्यो रूपं वनदवन औषध्यपरिवार न शक्यत्वं हेमं गिरवननदौ गभरयिति न वार्धक्यं शक्त्यं गतिरन वायुर्गति न वा जलो मार्गश्रेयं न च भवति शक्यं नरसदौ समस्तं ब्रह्माण्डं नमति निखिलन्मुहुर्मुहुः अजस्रगङ्गेया भवतनदसिद्धिर्वतुरिणा सौहिंस्रव्याघ्र प्रबलप्रतडापि गतिमति मनोगङ्गोद्भवैर्भवति कथमानः सदैति गतौ पूर्णरूपं प्रकृति नहि शक्य गतिमति क्षणौ यावद्रूपं कठिन ऋषिभिर्मोक्षदश्रुति महोद्योगनिद्रा विचरति है पूर्णदमिदम् अलोऽन्यग्रत्वा ग्रहपरिभवाशिष्यदपर महोचिन्त्यरूपं प्रभुमदगुरौ पूर्णदशिव स्वयं सिद्धौ योगभवदश्रुतिवेदक्षणतथौ शिवौ साक्षाद्रूपं कहि ज्ञानति ज्ञानं श्रुतिमः सतत्राज्ञः चैत्य शिवमय भवं वेदश्रुतिरे स्वकर्म देवोऽपि त्वमवद च सिद्धिं परिश्रुता महरूपं देया भव च महाप्रेम श्रियसौ भवत्कर्म कृष्ण परम प्रिय प्रीति नवश्रुता क्रतो पूर्णगीतां सहज गुरुवैर्नश्रियनिदं सपूर्णत्वं पूर्णकलतमः षोडशितकथा महौपूर्णज्ञान सहत शिव शाङ्कर्यश्रुति च स्वांशत्वं देव प्रहरमति
भाति ज्ञानार्णवैति मौद्व्याघ्ररूपं गजगणदयूथसहितरौ स्वधन्यत्वपूर्ण परमप्रियपूर्णत्वनिखिलौ महोत्काञ्चामरूपं विवशति भवद्भूप्रतिरतम् दिवि नित्यं चिन्त्य विवशतमहोत्स्पर्शक्रियते नवोन्मेषं रूपं पदमपरगन्धश्रुवयति भवेत् पूर्णपुण्यं पुरुषमपरोक्तभवनीति महोत्सर्वरूपं स्मितमिव इदौषेयप्रिय च सहस्रस्वर्गं च निवसति क्रियापूर्णैति वै स्मितास्य श्रेयशवनवदनं पूर्णरतनै वहं पूर्णश्रेय भवत भवयोगिमाश्रिये त्वहं प्रेमद्रूपं परममधुरश्रेय इति च न शक्यत्वं गानं श्रियप्रिय इतिर्वै श्रियमहो त्वसंसर्गदेया भवत परमोच्च सुखवदे द्वैकीनां स्वर्गं च सुरवदनप्यातृप्तैति न शक्यत्वं ज्ञानं न च विदुरप्रेम श्रियमहो न ज्ञानत्वं रूपं नैव दति पार्थक्य श्रियते परं सौभाग्यं वै सत सहचर्य विदुरवै दिवं देहं नित्यं भवमधुरस्वर्गमासहो भवित्ताश्चर्यत्वं विचरति भ्रमे व्यर्थैदरम् महाकाली लक्ष्मीं भवत भवदेवी वरवदे शिवो साक्षारूपं जगत्पति ब्रह्मा शिवो त्वदध्यानं ज्ञानं परिमदपरिपूर्ण इति च न वासं नित्यं त्वदवरदलक्ष्मी शतमिदं त्वपूर्णत्वं रूपं षट्
रचिते भवद्रूपं नित्यं श्रियप्रियमहो पूर्णैति च त्वमूढत्वं व्यर्थं जपति दिवमन्त्रममिदम् भवेत् क्रोधद्रूपं भवत महाकाल इति वदे त्वभस्मत्वरौद्र न च तवदनित्यं स इति त्वयि भस्म क्रोध न च वदत योगी यति महाकालीरूपं भवत भवरुद्र त्ववसहि भवेत् सर्वसौख्य वरवरदकण्ठं ससति महादेवी नित्यं भजति भववेदश्रुतिमती अजस्रनिर्बाध सह रुचिरकाट्य सनति महाकाली लक्ष्मी वरवरद नित्यं श्रियैदम् महोद्रूपं ज्ञानं जगद्गुरुश्रेष्ठं श्रितसः महासच्चिद्रूपं परमविरलशिष्यैति च न शक्यत्वं ज्ञानं न हि वदति ब्रह्माण्डनिखिलम् समस्तं श्रेयत्वं भवत भववेद सद्गुरो न ब्रह्मत्वं ज्ञानं न च भवति शक्यं तद्वदे न जानन्ति रूपं क्व च भवति शक्यत्वैति च मयि रूपं पुण्यं शतसहस्रकालं च निखिलम् अहो श्रेयप्रिय भवति भववाक्कौस्तुभमणि समस्तं प्रेमत्रं स च महतदेहवदवदम् परं सौभाग्यं च भवति नरदेहत्वैति च श्रियै प्राप्तं प्राप्य चरणवदधूलिं वदति वै अहं प्राप्यं रूपं चरणतलसेवामहमहो अथौ नेत्रं पूर्णकरुणभवनीत्य भवविधि नक्षेयं क्षोभं च सकलसुखप्रदं
सकलभवस्नानं गगनगन् समस्तसिद्धिर्वै सकलकरुणार्द्रश्रियमहो समस्तप्रियत्वं श्रियमहसहौ पूर्ण इति च परं प्राणस्नेहं विविधविधरूपं क्षणमहो जगन्तव्यं देय भवत भवसिन्धु गगनयोर् अनेकत्वरूपा भवत भवशिष्य दुःखदयो असीमत्वं सिद्धिर्वपुत वपुराकी गुरुवदौ औरूपं नित्यवरद भववज्रश्रियमहो महोत्स्वर्णं देयं निवसति करुणार्थवैदम् समस्तदुःखं च भवत भवसिन्धो अथ श्रियं महद्रूपं गेयं नहि मदन शक्यं स्वरसदं त्वशिष्यत्वगेय नहि वदति स्वर्गरुचिरहो न मोक्षत्वं काम्यं नहि भवति पूर्णमहमिदम् इदं शक्यं क्षणं त्ववरदरूपः गुरुश्रिय सहो जानन्तिर्वा महदमहशिष्यत्वैति च परं सिद्धर्वै न भवच परिपूर्ण श्रियमहो न ज्ञानं वैराग्यं नहि भवतु शक्यत्वमिति च तेजस्वं त्वं निखिलमहामन्त्रार्थवैति वरं देयं शिष्यमिति च भवसिन्धूढं वदति न हि शक्यं पूर्णं त्ववचरणसेवा श्रियमहो महात्माया काञ्चं न च वरदवेत्ता तत्त्वयि त्रयीसाङ्ख्यं वेद नहि शरत शक्यं भवनिद्यौ कृपानाथं नाथ भवत भवदेव निखिलत्वम् न हि जनं ज्ञानं न हि भवति चित्तं वरदत्वं
सिद्धिर्व्याप्तं त्वां तव चरणसिद्धिर्गतिमति तव दृष्टिं क्षिपां सकलभवसिद्धिर्वपि श्रुतिं महायोगरूपं तव च भवस्पर्शं समम् अहो रूपं प्रेमं भवत भववेदश्रियमहो महाश्रीगं श्रियं सृजत भवनङ्गवदतु नः ससिद्धयोगीर्वै सदा गृहपतिर्वै तव च वै महारूपश्रेय विविध भवयोगी श्रियदना महत्त्वपूर्णं त्वं विदविदवदारं वहतु नः सहै प्रिय श्रेय भव विदुरकामा मदन वै सश्रेणं पुष्पं च भवत भव विश्वश्रियसहि सधन्यस्तगेय महतु महपूर्ण सहक्रिया गुरुर्देवं देवं नहि भवतु शक्यं ब्रह्मरवै न सिद्धस्रयोगं नहि भ्रमरगुञ्जै उपवनै मृगीक्षीरैर्वैर्न नहि भ्रमति किन्नं वदतु न त्ववार्धक्यं श्रेय भवतु भवानित्य श्रियप्रिया कृतज्ञं ज्ञेयं च श्रियवदन पूर्णं भवतु नः सब्रह्माण्डक्षौणं सहि महि त्ववेद विदविधा समस्तं चैतन्यं श्रियसः महो पूर्ण इति च सधन्यस्तगेय निखिल गुरु वै श्रियनता गुरुदेव श्रेयवदन भव नित्यं परिवदन् कः वद निखिलत्वं पूर्णमन्त्र इतिर्वै सह त्वं वै यज्ञमन्त्रतन्त्रं त्वरौ ये सह श्रियवद ज्ञानं भवतु पूर्णः वदौ नः नैवचलधूर्त दोषपाप प्रपञ्च नैभवतु शक्यसारं पूर्णवैशेण नित्यम् धूलिश्रेषीर्मनित्यः प्राप्तप्रेम श्रियं वै त्वं दोषमुक्तरूप
निखिल मे पूर्णत्वं नहीं भवति ज्ञान सत्यं सिद्ध वै यौवनेत्रम् अहि भ्रमति नद समुद्रे जर्जरे रूप नित्यम् त्वं पूर्णपोत भवने भव नित्यदेव आर्तनाद वदने गुरुरूप श्रेय गुरुवर प्रभु पूर्ण त्वं वदं देवरूप भवति जन्म मोक्ष भ्रमति वै निर्निमेष नहीं वद जानन्ते त्वं वदे पूर्णश्रेयम् महदेव देव नित्यं त्वां गतित्वं प्रपद्ये गुरुवरमयि मोक्ष पूर्णपोत भवेत्तम् नहि शक्यत भवदेवा कुलत ज्ञानन्द चेद्वे गुरुवद वद मंत्र चरणत्वां पूर्ण सिंधु अहमयि भवार्थ नाद त्वं पूर्ण नित्यम् अभव मद योगी वेद पांगत्वपूर्णम् भवरूप महद योगी पूर्ण सिंधुं वदन्न त्वं नाम रूप जपतुं भव सिद्ध योगेन तत्त्वम् त्वं नाम सिद्धिर्भवतु भवतुं भव पूर्ण ज्ञानं तपस्वी न तन्त्रं मन्त्रं न स्तुति न वच ज्ञानं भवविधि विकारं मोहस्वं किमतद अतस्वमर्पिता त्वदृश्वं साचर्यं तव चरण सेवा मम हिते न देवो न अन्यं तव गुरुवदं त्वत्तव सौभाग्यं वै तव चरण सेवा मम वद गत संकालोऽपि च मदृष्टं भ्रमयति तवै सौभाग्यं वै चरणरजप्राप्तये भवनिधि मदीयं दासोऽपि गुरुवर भुज वै भववदे गत संसिद्धोऽपि गलितमदश्रुवदमनै आतौ काठिन्यं वै महत दुःखपीडा विनुत्वया अथ शिष्यौ सङ्गे यदि भवत सिद्धौ प्रववर कृपा कल्याणात्तं निखिल भव शक्यं सदमदै तपोपीता सिद्धा परमपि सहन्ते विरहजम् प्रबोधां प्राबल्यं
शुचितरमुदारं गृहगता अतो वै त्वं पूर्णं परिचरतु पायं शिवमयं विधानामेकं च श्रुतिसुखकरं शान्तसुभगं परितं पूर्णं च स्थिरमुपगतमाश्रमपदम् न वार्धक्यं दुःखं न हि मृत्युभयं न विनुत्वयम् त्वमेकं शरण्यमनुगहतु धन्यं वितरतु मनोहारी मुग्धं दीनद्युतिमयं शान्तसुखदम् न वेत्ति ब्रह्मत्व परिभ्रमति माया परवशा वयं योगारूढ परमपि रहस्यं न च गता समाबद्धः मायां कथमुपगमे त्वां गृहरता त्वदीयं कारुण्यं नयति सफलं जीवनदनम् त्वमेवं कारुण्यं नवनवतरं सत्त्वममलं परं स्नेहाधीनं परमवशगं शान्तमधुरम् त्वमेवं सौन्दर्यमहमपि च धन्यं त्वद्गता इमं लोकं धन्यं युगमपि च धन्यं त्वदिगमान् तपः पूतः देह परमरमणीयं तव वचः अबाधं पौरुषं तव च विमलं संयति मनः किमाख्येयं दिव्या ननु भुजबलं कान्तमखिलम् अहो धन्यं धन्यमिति वदति पूर्णं ऋषिजनम् महोस्त्वं देवस्त्वं परिचरसि कर्मादिशुरता अजस्रं निर्बाधं शुचितरमुदारमविकलम् अतः स्वं संयाचे निखिल विजितात्मा युगधरा श्रियत्वं श्रेयत्वं परिचरति सिद्धाश्रमपदे यदा देव्यमात्मा अवतरति कश्चिद्भुवि तदा युगाधारं सर्वं
भवसङ्गं सुचरितम् समसमयि पूर्णमिति गतमिदं ज्ञानमनघम् त्वया सत्यं सत्य पुनरपि पुनः पावनकृतम् अहो मन्ये दिव्यं त्वयि परिगता षोडशकला त्वमेकाकी पीतं सकलगरलं शाम्भवमिव अनिर्वेदं तपमपि च सहते शान्तमतुला त्वया धन्यं पुण्यम् अधिगतमिदं भारतभुवम् तवैतत्सत्कार्यं जगति महनीयं नवमिति सचैतन्यं सौख्यं परमपवनं प्रेमधिगतम् सदात्मा सम्बन्धः भवति मधुरः सत्त्वनिरतः न श्रेयः प्रियश्च न च श्रियकरः दैहिकगतः निरौपम्यं सत्त्वं परिभवपदात्सोपमजगत् न सोमः सूर्याग्नौ क्वचिदपि स्थितिं यान्ति निकला सरजो हिंशैलपरिणत इव मानमधुरा रसाधारः सारा सततचरणौ क्षालनपरा वयमायावद्धा गृहपरिगता श्रुसहिता सकारुण्योपेता प्रतिपदतवाराधनपरा सदा प्राणादीना प्रतिदिवसमाराध्य गणिता इदानीं त्वं देव प्रतिव्रजतु तन्मानवभुवम् सचैतन्यं नित्यं परमसुखदं भारतभुवम् तपापुञ्जै पूतं चरणरजसा ते परिणुतम् इदानीं सन्तप्ता तव विरह दुःखेन भरितम् इदं श्रावं परिव्रजतु देवनिखिलत्वम् औ प्रियः देहमुदभरितमाङ्गल्यममना
त्वदीयं तन्नाम परमपवनं चास्य श्रवणं सवैधन्यं धन्यमिति च तव दृष्टिं परिगमा सदा सत्यं सत्यं परमसुखदं दर्शनसुखम् न प्राप्तव्यं मन्त्रं नहि च गमनं तान्त्रिकविदौ न काचिद्वाञ्छास्ति विविधसिद्धिं प्रगमनं न लक्ष्यं भिन्नं च तव चरणसेवां परिणुतम् अतस्त्वां संयाचे तव चरणसङ्गं सुखकरम् नमो सिद्धयोग सततचरणौ क्षालनक्षमा असौ कल्पो धन्यः कुसुमकुसुमै मोदनपरा परं धन्यः सङ्गचरणरजपूतः समुदिता तमेवां सम्प्रीतं परिणीतहस्तं वदसि यदा सिद्धात्मा सावतरति कश्चिन्मनुभव तदानेका देवा परिधृतशरीरं च परिता तमर्चन्ते नित्या विविधसेवा सुललिता इयं धन्या भूमि परिचरण मात्रेण पवना तवाधीना चेत प्रबलतम माया परवश न वै ते विन्दन्ति परमानन्दनिखिलम् कृपापेतो नाथ परिचरतु किञ्चित् महावीरम् कृतज्ञं ते सन्तो जनिमरणबन्ध विगलिता न काङ्क्षे दिव्यत्वं नहि विविधभोगा बलिवृतं पदं प्राप्तं श्रेयं सकलसुखदं मानमधुरम् मद्ज्ञानं श्रुतिसमुदितं यत्ततः किम् त्वया भिन्नं सर्वं निखिलपरकीयं न शुभदम् अहो धन्यं देवा तव चरणसेवामुपगता
परं ब्रह्मसि त्वं गतमपि उदारं च ऋषया स्वसौभाग्यं श्रुत्वा परिजहति ते तापसफलम् त्वदीयं दिव्यं तत्परमं दर्शनमिदम् अयं शिष्यसङ्गः तव विरहितः नानुरमते सखेदः देवेशः क्षुभितं चात्र भ्रमति इदानीं त्वां द्रष्टुं स्थिरतर प्रयासं प्रथयति सदा सिद्धैर्धेयः कृतयतु च तत् पावयतु च कलावेदोद्गीता जगति विचिता षोडशविधा त्वमेवं सम्पूर्णः चतुरधिकषष्ठी परियुता दिव्यं मुनिजनयुतं भारतभुवन् मदाह्वानं श्रुत्वा परिव्रजतु देवनिखिलत्वम् परं सिद्धस्त्वं वै परमगुरुनित्यं जगति च तवाधीनं तेजः प्रबलतं रूढिं विदहने इदानीं श्रूयन्ते बहुविध पुरा प्रोक्तं कथा त्वमेकाकी सर्वं क्षुभितम् आश्रमपदम् परं दीनासिद्धि सकलशुभदं त्वच्चरणयो तव स्पर्शं सिद्धि परमपि च सौभाग्यजनक यदेनं त्वं स्पर्शं कृतवती तदा सैव सुदना वयं धन्या प्रीता तव चरणछायामुपगता इदानीं वेदास्त्वं स्तुतिमुपगता च प्रतिदिवम् इयं लीलाभूमिरचयति विधाता त्वधिगता भाग्यं सत्यं सकलब्रह्माण्डस्य नियतम् अतो नाहं जाने तव चरणसेवां कृतविधिम् परं पूतं देवगृहमिव त्वदीयं प्रियवपु
विराजन्ते देवा परमिदमुरारेण सहिता कमाराध्ये देवा श्रुतिषु बहुदेवा श्रुतधिया इदानीं त्वं धेया परमपि च गेयः प्रियकरा किमेवं गेयं तद्बहुपकृतं त्वं जगति वै प्रसादं सम्यक्तं ललितं प्रेमजनकं सदैतत्सल्लव्यं परमं च नयनयो परिप्लावं सौख्यं तव विरहितं प्रेमद्विगतम् उदन्तं बालार्कं सततविमानः गूयति निजम् उलूको न शान्तहरविजनितसौख्यं न शयते तदा तद्वैचित्र्यं गृहपरिगता साधकजना सुचैतन्यं दिव्यं गुरुमपि न जानन्ति निखिलम् समागेयः शुक्रग्रह सततसौन्दर्यविदिषु न चैवान्यं किञ्चित् प्रतिपदत समतां तन्मयम् परं वै तत्रापि श्रुतिसुखकरं सारविभव अयं लोकः धन्यः प्रकृतिविविधचित्रमगता सदानन्दः शान्तः कृतनृतवतः सम्पदे त्वया सार्धं ज्ञात्वा पशुपतिशिवः तत्र विलसत् देव्यं दृश्यं कमलनयनः साग्रगता समस्तं ब्रह्माण्डं परिगतमुदारं नृत्यमयम् समीढं त्वं दिव्यं नहि समवजानन्ति निखिलम् तवाधीना प्राणगृहपरिगतानां शिवतरा गता सारूप्यं ते परमपि च सत्यं शुच्यवता प्रभो सर्वशक्तः क्षमयतु च करुणा लयवशा अहो भाग्यं तेषां तव च शिवरूपे समयिता इदानीं व्रजन्ते त्वयि परिगता आश्रमपदे
परमायावद् चिर प्रकृति दीनागृहगत सदैवं त्वां मायां परिहरतु सौख्यं वितरतु त्वमेव माधुर्यं त्वमच निखिलं स्नेहनिलयम् त्वमेव चैतन्यं त्वमच सकलाधारनिवृत्तं त्वमेव साफल्यं निखिलतपसाराधनविधौ सदा सिद्धा देवा परमदर्शन लालन पर प्रभो शून्यमितं तव चिरहितं लोकललितं मरीयमावरमृदन परिपूर्णं विगलितं त्वमिदानीं शीघ्रं प्रतिव्रजतु हि त्वा तृणमिव सदा गमनं चैव परमरमणं प्राणजनकम् तदासीतकालः परमरमणीयः सुखमय भवतीशा रात्रि परम सौरभमयी सदा सौख्यं चित्रं क्षणप्रतिक्षणं वर्धनपरं परमोदं दत्ते मधुरं तेऽपि निखिलम् अथायं तो देहा परमपवनं तीर्थमतुलम् स्थितं सर्वं तीर्थं स्थिरतरमुदारं शुचिमयम् तदेवं त्वां लब्ध्वानुभवति सर्वं गुणमयम् अहो तीर्थं सर्वं प्रतिगमन मायासन्नपरम् तदासि त्वं कृष्णः प्रतिदित शरीरं शुचिमय महारासस्तत्र कृतवती शुभे द्वापरयुगे इदानीं त्वं गेया कृतवती महाराजसकलैः परमोदं धत्ते परमसुखदं भारतभुवम् वयं शिष्याधन्यगतमनुचरत्वं निखिलते यतो नानारूपं प्रचितमपि त्रैलोक्यविभवम् विदते त्वं नित्यं प्रणीत नवं साधनविधिं
परं रूढिं त्यक्त्वा नवनवतरं दानकुशला महत्सौभाग्यं तव चरणसेवां प्रकुरुते परं सौभाग्यं तत्सततमपि सामीप्यमभज भवन्तं सम्प्राप्य परिचरति सौभाग्यपरता मोचं तद्भाग्यं परिवदसि नाम्ना त्वमसि त्वमेवं सर्वस्वं परमपुरुषः शान्तनिखिल समस्ते ब्रह्माण्डे तव च निर्बाधं गतिगतम् समेषां वेदानां त्वमसि निखिलसारविभवा प्रतीक्षामो नित्या तव प्रतिगतं शान्तनिलये त्वमेवं प्रत्यक्षं धृतमय वपुः प्रेमदिगतं समस्तं ब्रह्माण्डं कलितललितं सौख्यजनकं त्वदीयं तद्रुद्रमपरविपुराक्षेण जनितं तदा तद्रूपं च कठिनं भीतिसहितम् पयः पारः वारः करुणरसधारा नवसिता क्षमाशीलो नाथ परिहरसि दोषात्तन्नमिद वात्सल्यं ते हृदि च समभावं सुजनकं परं सौभाग्यं तदुभयविधगरिमा गुणमया न चैतत्सह्यं ते मुदितम् आश्रमपदे विदूरं किं सर्वं तव प्रतिगतिः खेदजनकं न जानीमो मायां परमपदवी चात्र कीदृशी किमर्थं शरण्यं परिपतति संतापयति च इमामाक्षिं गेयं परमपि च लोकानुचरितम् विधत्ते सत्कार्यं गुरुतरविरोधेऽपि नितरम् यदा सिद्धे सङ्गे कृतवती त्वया नूतननवम् तदा सन्त्रासहतिहितकरः साहसमया परं पूतं सत्
सत्यं परम शुचि वेद ध्वनिनुतं सचैतन्यं दिव्यं प्रकृतिविकृतिं नात्र श्रयते इमं सिद्धं संगं परमसुखदं चेतिरमसे इमं लोकं धन्यं सकलशुचिसौभाग्यजनकम् परं काठिन्यं तद्गहनतमशास्त्रार्थग्रहणं न किञ्चित् प्रायोज्यं विविध विद्यापरिगतं रहस्यं विज्ञातुं सकलविदतत्त्वार्थग्रहणे सुधेयोतचरणौ सकलसुखदं सेवनविधि मदीयोऽयं भावः कथमुपगमे स्वार्थशमनं यतो वै ते सर्वे किमपि परिलब्धा अनुगता त्वमेकाकी सर्वं सकलपरिवादमनुनतम् इदं स्मारं प्रविदारं भवति त्वयातीतः कामः पशुपतिपरिश्रापगरिला समस्तं सौन्दर्यं प्रहृतजगच्च त्वयिश्रितम् विशिष्टं चैतन्यं प्रकृतिनितरां वै जनयति इदानीं दहमाण्डं नयति निखलं त्वां गुणमयम् त्वमेवं प्रत्यक्षं विमलसरितः ज्ञानमनघा इयं वाग्देवी ते वचसि सहिता पूर्णमनसा कथं वा सह नित्यं प्रतिफलमुदारं सत्वया न चेत्प्रीतं पुण्यं सकलविफलं जीवनदुरम् इदानीं न सेयं चिरविरहजं जीवनमिदं वरं मृत्युर्यत्र परमसुखदं खेदरहितम् इदानीं सन्तप्ता तव च प्रियशिष्या प्रियजना इदं ध्येयं नित्यं प्रतिव्रजतु शीघ्रं निखिलत्वम् स्तोत्रं वै च महिम्नां वै श्रेष्ठं प्रामाण्येव च स्वतः उत्पन्नारहेयं नात्र संशयः
न भक्तिर्न च वै स्तोत्रं न मन्त्रं स्तोत्र एव च सारतन्त्रश्च मन्त्रश्च मूलं भक्तिश्च पूर्णतः न स्तोत्रमन्त्र न ज्ञानं न ध्यानं न जपं विधि स्वतः यः स्तोत्र तत्सिद्धिं चैतन्यं पूर्णवाग् भवेत् दीक्षादानं जपस्तीर्थं ज्ञानं यज्ञं च व्यर्थयः यः स्तोत्रकौस्तुभं श्रेष्ठम् अन्यत्र किं प्रयोजनम् न रोगं शोकदुःखं च राज्यकोपो न सङ्कटः एकवारं पठेत् स्तोत्रं पूर्णसिद्धिश्च वाग्भवेत् धर्मार्थकाममोक्षाणां यस्तोत्रं वरदायकः प्राप्यते पुत्रपौत्रं च धनं लक्ष्मी श्रियं भवेत् अधर्मपापविचार श्रद्धायुक्तं पठेन्नरः मुक्तपापं च दोषं च पूर्णसिद्धिर्न संशयः गुरुपूजां करोतिर्वै एकविंशतिकं पठत् एकादशे दिने कुर्यात् पूर्णसिद्धिं लभेन्नरः न तत्त्वं यजानाहं न साध्यं ध्यानयोगनः पूर्णसिद्धिं भवेल्लाभं पठे स्तोत्र नरो तु यः दिवसो पूर्णसिद्धिर्वै एकवारं पठन्ति यः सकलं कार्यसिद्धिश्च पूर्णसिद्धिश्च लभ्यते लक्ष्मी शतसहस्रेश्च प्राप्यते पठतं नरः रोगं शोकं च दारिद्र्यं नश्यन्ति धनसहस्रियम् ब्रह्माण्डोत्पन्नश्लोकं च अगर्भास्तोत्रसञ्जये सिद्धसिद्धिर्वपूर्णं च अहेयं सिद्धिवाग् भवेत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।